Welcome to Daily Chant Sloka. Happy Gita Jayanti and Vaikunta Ekadasi. On the occasion of Gita Jayanti, we will start Srimad Bhagavad Gita slokas also. Now we will chant Srimad Bhagavad Gita 12th chapter. Om Shri Paramatmane Namaha. Adha द्वादशोऽध्यायः भक्तियोगः श्रीमद्भगवद्गीता. अगेन ओम श्री परमात्मने नमः. अध द्वादशोऽध्यायः भक्तियोगः श्रीमद्भगवद्गीता. अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. श्री भगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः श्रद्धया परयोपेताः ते मे युक्ततमा मताः. मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः. एत्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते एत्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषां अव्यक्तासक्तचेतसां क्लेशोऽधिकतरस्तेषां अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते क्लेशोऽधिकतरस्तेषां अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते
देहवद्भिरवाप्यते क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते. Subscribe chant Sloka 4, 5, 6. Thank you.